ॐ क्रीं कालिकाय नमः। ॐ क्रीं कालिकाय नमः। करालवदनां घोरां मुक्तकेशीं चतुर्भुजां कालिकां दक्षिणां दिव्यां मुण्डमाला विभूषितां सद्य छिन्न शिर खड्गवामाधोर्धम् कराम्बुजा अभयं वरदं चैव दक्षिणोर्ध्वाध पाणिका महामेघप्रभां श्यामां तथा चैव दिगम्बरीं महामेघप्रभां श्यामां तथा चैव दिगम्बरीं कण्ठावसक्तमुण्डाली गलद्रुधिरचर्चितां कण्ठावसक्तमुण्डाली गलद्रुधिरचर्चितां कर्णावतंसतानीत शवयुग्मं भयानकां कर्णावतंसतानीत शवयुग्मं भयानकां घोरदंष्ट्रां करालास्यां पीनोन्नतपयोधरां घोरदंष्ट्रां करालास्यां पीनोन्नतपयोधरां शवानां करसङ्घातैकृतकाञ्चीः सन्मुखीं सिक्तद्वयगलग्रक्तधारां विस्फुरिताननां घोरावां महारौद्रीं श्मशानालयवासिनी बालर्कमण्डलाकारं लोचनत्रितयान्वितां बालकमण्डलाकारं लोचनत्रितयान्वितां दन्तुरां दक्षिणव्यापी मुक्तालम्बिकचोच्चयां पुरां दक्षिणव्यापी मुक्तालम्बिकचोच्चया शवरूपमहादेव हृदयोपरि संस्थितां शवरूपमहादेव हृदयोपरि संस्थितां शिवाभिर्घोररावाभिश्चतुर्दिक्षु समन्वितां महाकालेन च समं विपरीतरतातुरामरां सुप्रसन्नावदनां स्मेरानन सरोरुहां एवं सञ्चयन्त यत्काली सर्वकाम समृद्धिदा इति दक्षिणकालिक ध्यानम् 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 इति दक्षिणकालिक ध्यानम्